శ్రీమాత్రే నమ పంచశతి నాలుగవ శతకం శతకములోని ఒకటి నుండి పది శ్లోకములు మోహాంధారీడే మూకాత్మనామక్యా శ్రీకాంచిదేశిశిరీకృతి वलोकान् मा मातर्जयन्ति ममताग्रह मोक्षणानि माहेन्द्रनीलरुचिशिक्षणदक्षिणानि कामाक्षि कल्पितजगत्त्रय त्वद्वीक्षणानि वरद आनङ्गतन्त्रविधिदर्शितकौशलानाम् आनन्दमन्दपरिघूर्णितमन्थराणाम् तारल्यमम्बतवताडितकर्णसीम्ना कटाक्षनिरीक्षणाना कल्लोलितेन करुणारसवेलितेन कल्माषितेन कमनीयमृदुस्मितेन मा मञ्चितेन तव किञ्चन कुञ्चितेन साहाय्यकम् गतवती मुहुरार्जुनस्य मन्दस्मितस्य परितोषित भीमचेताः कामाक्षि पाण्डवजमु चलति कटाक्षलक्ष्मीः अस्तं क्षणान् नयतु मे परितापसूर्यम् आनन्दचन्द्रमसमानय प्रकाशम् कालान्धकारसुषमाम् कलय निशागमस्ते ताटङ्कमोक्तिकरुचाङ्कुरदन्तकान्तिः कारुण्यहस्तिपशिखामणिनाधिरूढः पशिखामणिनाधिरूढः उन्मूलयत्वशुभपादपमस्मदीयम् कामाक्षितावककटाक्षमतङ्गजेन्द्रः छायाभरेण जगतां परितापहारी कारुण्यनाम श्रीः कारुण्यनामविकिरन्मकरन्दजालम् कामाक्षि राजति कटाक्षसुरद्रुमस्ते का सूर्याश्रयप्रणयिनी मणिकुण्डलांशु लौहित्यकोकनदकाननमाननीया यान्ति तव स्मरहरान कान्ति कामाक्षि राजति कटाक्षकलिन्दकन्या प्राप्नोतियं सुकृतिनं तव पक्षपाता कामाक्षिवीक्षणविलासकला पुरन्ध्री सद्यस्तमेव किल मुक्तिवधूर्वृणीते तस्मान्